ओम श्री गुरुभ्यो नमः। हरिः ओम। As a prerequisite, take head bath and perform Sandhya Vandanam before commencing this Upakarma. All the items required to perform the Upakarma or Avaniyavitam are mentioned below this video. ऋग्वेद ब्रह्मयज्ञम् आचम्य Consume water each time while reciting the mantras. Refer the video and follow the actions to perform Achamanam. अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः, केशव, नारायण, माधव, गोविन्द, विष्णु, मधुसूदन, त्रिविक्रम, वामन, श्रीधर, ऋषिकेश, पद्मनाभ, दामोदर. Prayer to Lord Ganesha by reciting mantras and performing this action. शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्न उपशान्तये. प्राणायामं. Refer the video and perform pranayamam by reciting the mantras. ॐ भूः, ॐ भुवः, ॐ सुवः, ॐ महः, ॐ जनः, ॐ तपः, ॐ सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवस्वरोम्. And touch your right ear. ॐ बों बों. Sankalpam. Keep your left hand on your right thigh and the right hand over the left hand. Recite the following mantras. ममोपार्थ समस्त द्विरित क्षयद्वारा श्री परमेश्वर प्रीत्यर्थं ब्रह्मयज्ञं करिष्ये. ब्रह्मयज्ञेन यक्ष्ये. Wash both your hands reciting this mantra. उपस्पृश्य वृष्टिरसि विश्चमे पाक्मानम् अमृतात् सत्यम् उपैमि. Take some water in your hand and pour it around your head as seen and recite Gayatri mantra 3 times. ॐ भूर्भुवः सुवः तत्सवितुः वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. तत्सवितुः वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. Follow the video carefully to perform chandas while repeating these mantras. अग्निमीले इत्यादीनां छन्दसाम् अग्नादयो देवताः गायत्रीनि छन्दांसि ब्रह्मयज्ञ विनियोगः. Continue reciting the following mantras. ॐ अग्निमीले पुरोहितं यज्ञस्य देवमृत्विजं होतारं रत्नधातमम्. ॐ अथ महाव्रतम्. ॐ एष पन्था एतत्कर्म. ॐ महाव्रतस्य पञ्चविंशति सामिदेन्यः. ॐ उक्त
वैतानि वैतानि कानि गृह्यानि वक्ष्यामः। ॐ इषेत्वा ऊर्जेत्वा वायवस्था उपायवस्था देवो वः सविता प्रापयतु श्रेष्ठतमाय कर्मणे। ॐ अग्न आयाहि वीतये गृणानः हव्यतातये निहोता सत्सि बर्हिषि। ॐ शन्नो देवी रभिष्टाय आपो पवन्तु पीतये संयोः रभिश्रवन्तु नः। ॐ समाम्नायः समाम्नातः वृद्धिरातै च मयरसत जभन लघुसंहितम् अत शिक्षां प्रवक्ष्यामि। गौः गुमा जुमा क्षुमा अथातौ धर्मजिज्ञासा अथातौ ब्रह्मजिज्ञासा योगीश्वर याज्ञवल्क्यं नारायणं नमस्कृत्य तच्छंयो रावृणीमहे। गातुं यज्ञाय गातुं यज्ञपातये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जीगातु भेषजं शन्नो अस्तु द्विपते शं चतुष्पते। Recite the following mantras 3 times. ॐ नमो ब्रह्मणे नमो अस्तु अग्नये नमः पृथिव्यै नमः ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे महते करोमि। ॐ नमो ब्रह्मणे नमो अस्तु अग्नये नमः पृथिव्यै
नम ओषातिभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे महते करोमि ॐ नमो ब्रह्मणे नमो अस्तु अग्नये नमः पृथिव्यै नम ओषादिभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे महते करोमि. Take some water in your hand and recite this mantra. पृष्ठिरसि पृश्च मे पाक्मानं ममृतात् सत्यम् उपागाम्. Pour the water in your hand around your head and then repeat this mantra. देवऋषि पितृतर्पणानि करिष्ये. Keep your hands straight as seen and pour water to let it down on the plate while reciting Tripyatu. प्रजापतिस्तृप्यतु ब्रह्मा तृप्यतु वेदास्तृप्यन्तु देवास्तृप्यन्तु ऋषयस्तृप्यन्तु सर्वाणि छन्दांसि तृप्यन्तु. ओङ्कारस्तृप्यतु वषट्कारस्तृप्यतु व्याहृदयस्तृप्यन्तु सावित्रीस्तृप्यतु यज्ञास्तृप्यन्तु द्यावा पृथिवी तृप्येताम् अन्तरिक्षं तृप्यतु अहोरात्राणि तृप्यन्तु सांख्यास्तृप्यन्तु सिद्धास्तृप्यन्तु समुद्रास्तृप्यन्तु नद्यस्तृप्यन्तु गिरयस्तृप्यन्तु क्षेत्र औषधि वनस्पति गन्धर्वाः अप्सरसः तृप्यतु नागास्तृप्यन्तु वयांसि तृप्यतु गावस्तृप्यतु साध्यास्तृप्यतु विप्रास्तृप्यतु यक्षा तृप्यतु रक्षांसि तृप्यतु भूतानि तृप्यतु एवमन्दानि तृप्यतु. Wear your existing sacred thread like a garland. Fold your fingers and keep your thumb up like this. Pour water inside your hand every time you say Tripyatu and let it down on the plate. शदर्चनस्तृप्यतु शदर्चनस्तृप्यतु माध्यमा तृप्यतु माध्यमा तृप्यतु कृत्समदस्तृप्यतु कृत्समदस्तृप्यतु विश्वामित्रस्तृप्यतु विश्वामित्रस्तृप्यतु वामदेवस्तृप्यतु वामदेवस्तृप्यतु अत्रिस्तृप्यतु अत्रिस्तृप्यतु भरद्वाजस्तृप्यतु भरद्वाजस्तृप्यतु वसिष्ठस्तृप्यतु वसिष्ठस्तृप्यतु प्रगादास्तृप्यतु प्रगादास्तृप्यतु पावमान्या तृप्यतु पावमान्या तृप्यतु क्षुद्रसूत्रास्तृप्यतु
क्षुद्रसूत्रास्तृप्यतु महासूक्तास्तृप्यतु महासूक्तास्तृप्यतु। पितृतर्पणम्। If your father is alive, wear the sacred thread on your left hand wrist like this. If your father is not alive, wear your sacred thread completely onto your left side as shown. Keep your fingers crossed with your thumb facing down on the right side. Pour water inside your hand 3 times when reciting Tripyantu. सुमन्तु जैमनी वैशम्पायन पैलशूत्र भाष्यभारत महाभारत धर्माचार्याः मरचापल தான் விடணும். திருப்யந்து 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 जानन्ति बाहवी गार्य गौतम शाकल्य बाप्रव्य माण्डव्य माण्डूकेयाः तृप्यन्तु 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 गर्गी वाचक्नवी तृप्यतु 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 वडवा प्राथीतेयी तृप्यतु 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 सुलभा मैत्रेयी तृप्यतु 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 कहोलं तर्पयामि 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 कौशीतकं तर्पयामि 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 महाकौशीतकं तर्पयामि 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 पैण्यं तर्पयामि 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 महापैण्यं तर्पयामि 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 सुयज्ञं तर्पयामि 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 सांख्यायनं तर्पयामि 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 ऐद्रेयं तर्पयामि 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 महेद्रेयं तर्पयामि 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 शाकलं तर्पयामि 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 बाष्कलं तर्पयामि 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 सुजातवस्त्रं तर्पयामि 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 औदवाहिं तर्पयामि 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 महोदवाहिं तर्पयामि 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 सौजामिं तर्पयामि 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 शौनकं तर्पयामि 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 आश्वलायनं तर्पयामि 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 ये चान्ये आचार्याः ते सर्वे तृप्यतु तृप्यतु तृप्यतु. Wear your sacred thread in the right side position and then perform Achamanam. आचम्य च्युताय नमः अनन्ताय नमः गोविन्दाय नमः केशव नारायण माधव गोविन्द विष्णु मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर. ओम.
ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। आचम्य अच्युताय नमः। अनन्ताय नमः। गोविन्दाय नमः। केशव, नारायण, माधव, गोविन्द, विष्णु, मधुसूदन, त्रिविक्रम, वामन, श्रीधर, ऋषिकेश, पद्मनाभ, दामोदर। Take one pavitram, the sacred grass ring. If there are elders at home like father or grandfather, give it to them and take their blessings with akshada or white rice. While they say Dirka Ayushyamastu and then get it from them. If not, just put some akshada on your head and wear the pavitram on your right hand ring finger. शतञ्जीवेम शरदः शवीराः पवित्रं धृत्वा। Now take 2 pieces of darba, the sacred grass, and put it under your legs like this. दर्भेष्वासीनः। Take some water and clean both your hands repeating this mantra. उपस्पृश्य। Again, take 2 cut pieces of darba, the sacred grass, and wear it along with the pavitram in the right hand ring finger and say this mantra. दर्भान् धारयमानः। Worship to Lord Ganesha by repeating the mantras and actions. शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्न उपशान्तये। Follow the video and do pranayamam reciting these mantras. ॐ भूः, ॐ भुवः, ॐ सुवः, ॐ महः, ॐ जनः, ॐ तपः, ॐ सत्यं तत्सवितुः वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवस्वरोम्। Now touch your right ear. ओम ओम ओम। संकल्पों ममोपार्थ समस्त विरित क्षयद्वारा श्री परमेश्वर प्रीत्यर्थम अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्य अभ्यन्तरः शुचिः मानसं वाचिकं पापं कर्मणा समुपार्जितं श्रीराम स्मरणेनैव व्यपोहति न संशयः। श्रीराम राम राम तिथिर्विष्णुः तथा वारः नक्षत्रं विष्णुरेव च
योगश्च कारणञ्चैव सर्वं विष्णुमयं जगत् श्रीगोविन्द गोविन्द गोविन्द अद्य श्री भगवतः आदिविष्णोः आदिनारायणस्य अचिन्त्या अपरिमितया शक्त्या ह्रियमाणस्य महाजलौकमध्ये परिभ्रमतानाम् अनेककोटि ब्रह्माण्डानाम् एकतमे पृथिवी अप्तेजः वायु आकाश अहंकार महत् व्यक्तैः आवरणैः आवृते अस्मिन् महति ब्रह्माण्ड करण्ड मध्ये भूमण्डले पुष्कर द्वीपान् मध्ये प्रदेशे जम्बोद्वीपे भारतवर्षे भरतकण्ठे प्रजापतिक्षेत्रे दण्डकारण्ये चम्पकारण्य विद्यारण्य वीक्षारण्य वेदारण्य आध्यात्मिक पुण्यारण्यानां मध्य प्रदेशे कर्मभूमौ रामसेतु केदारयोः मध्यवर्तनी भागीरथी गौतमी कृष्णवेणी यमुना नर्मदा तुंगभद्रा त्रिवेणी मलापहारिणी पुण्यनदी विराजिते अतल वितल सुतल तलातल रसातल महातल पाताल लोकाख्यम पाताल सप्तलोकानाम् उपरितले भुवर्लोक सुवर्लोक अहोलोक जनोलोक
तपोलोक सप्तलोकाख्य लवणयिक्षु सुरासर्पी दधिक्षीर शुद्धोदक कर्णवैः इंद्रप्रस्थ यमप्रस्थ अवंतिकापुरी अस्तिनापुरी अयोध्यापुरी मधुरापुरी मायापुरी काशीपुरी कांचीपुरी पुण्यपुरी विराजिते सकल जगत्सृष्टुः पराब्ध द्वय जीविनः ब्राह्मणः द्वितीय पराब्धे पंचाशत् ध्वर्दौ प्रथमे वर्षे प्रथमे मासे प्रथमे पक्षे प्रथमे दिवसे अहनी द्वितीये यामे तृतीये मुहूर्ते स्वायंभुव स्वारोचिष उत्तम तामस रैवत चाक्षु साक्षिषु चक्षु मनस्विति तेषु सप्तमे वैवस्वत मन्वन्तरे अष्टाविंशति तमे कलियुगे प्रथमे पादे शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादि षष्ठी संवत्सराणां मध्ये शार्वरी नाम संवत्सरे दक्षिणायने ग्रीष्म ऋतौ कटकमासे शुक्लपक्षे पौर्णमास्यां शुभतिथौ वासरः इंदुवासर युक्तायां श्रवणनक्षत्र युक्तायां आयुष्मान नामयोग भव नामकरण सकल विशेषण विशिष्टायाम् अस्यां शुभदितौ अनाद्य विद्या वासनया
प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु योनिषु पुनः पुनः अनेकथा जनित्वा केनापि पुण्यकर्म विशेषेण इदानीं तन मानुष्ये द्विजन्म विशेषं प्राप्तवतः मम जन्माभ्यासात् जन्मप्रभृति एतत्क्षण पर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धके च जाग्रते स्वप्न सुषुप्त्य अवस्थासु मनोवाक्काय कर्मेन्द्रिय ज्ञानेन्द्रिय व्यापारैः संभावितानां इह जन्मनि जन्मान्तरे च अज्ञानकृतानां महापादकानां महापादक अनुमन्त्रत्वादीनां समस्त पादकृतानां उपपादकानां अपात्रीकरणानां जातिभ्रंश कराणां विहितकर्म त्यागादीनां ज्ञानतः सकृत्कृतानां अज्ञानतः असकृत कृतानां सर्वेषां पापानां सद्यः अपनोदनद्वारा विनायकादि समस्त हरिहर देवता स्वामी सन्निधौ देव ब्राह्मण सन्निधौ श्रावण्यां श्रवणनक्षत्रे अतीयमानानां छन्दसाम् अध्याय उत्सर्जनांग सावित्र्यादि नव
प्रधानदेवताम् अग्नियादि विंशति मंडल देवतां ब्रह्मयज्ञ देवतानांच तर्पणेन सह अध्याय सह अतीयमानानां छन्दसां पुनः वीर्यवर्तार्थम् अध्याय उपाकर्म करिष्ये तदंगं मम शरीर शुद्ध्यर्थं शुद्धोकरण स्नानमहं करिष्ये. Remove the cut piece darbas from your right hand and throw it away to the left side. Now wash your hands. If possible, take head bath again and return to continue the rituals. If you cannot take head bath again, recite the following mantras by taking some water in your hand and sprinkle it on your head. Start by closing the water in the Panchapatra and pray to all the rivers by repeating the mantras and actions. अतिक्रूर महाकाय कल्पान्त दहनोपम भैरवाय नमस्तुभ्यं अनुज्ञां दातुमर्हसि दुर्भोजन दुरालाभ दुष्प्रतिग्रह संभवं पापं हर मम क्षिप्रं सत्यकन्ये नमोस्तुते गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुकावेरी जलेऽस्मिन् सन्निधिं कुरु. Those who can take bath again can leave now and need not perform this following Apashishta mantra. For those who cannot take head bath again, recite the following mantras and sprinkle water on your head with your ring finger. आपोगिष्ठा मायो भुवाः स्थान ऊर्जे दधातन महेरणाय चक्षासे यो वः शिवत मूरसाः तस्य भाजय तेहनाः उशतीरिव मातराः तस्मा अरंग मामवाः यस्सक्षयाय जिन्वाथ भूर्भुवस्सुवो भूर्भुवस्सुवो भूर्भुवस्सुवः.
remove the pavitram, the sacred grass ring, from your right hand ring finger and put it inside the Panchapatra, the vessel from which you take water. सावित्र्यादि तर्पणम् आचम्य अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः, केशव, नारायण, माधव, गोविन्द, विष्णु, मधुसूदन, त्रिविक्रम, वामन, श्रीधर, ऋषिकेश, पद्मनाभ, दामोदर. Wear the pavitram that you kept inside the Panchapatra. पवित्रं धृत्वा. Add some akshada, white rice, in the Panchapatra. Keep your hand forward as seen and pour water when you say the Tarpayami mantra. सावित्रीं तर्पयामि, ब्रह्माणं तर्पयामि, श्रद्धां तर्पयामि, मेधां तर्पयामि, प्रज्ञां तर्पयामि, धारणं तर्पयामि, सदसस्पतिं तर्पयामि, हनुमन्तं तर्पयामि, छन्दांसि ऋषीन् तर्पयामि, अग्निं तर्पयामि, अप्तृणसूर्यं तर्पयामि, अग्निं तर्पयामि, शकुन्तं तर्पयामि, अग्निं तर्पयामि, मित्रावरुणौ तृप्येताम्, अग्निं तर्पयामि, अपस्तर्पयामि, अग्निं तर्पयामि, मरुतस्तर्पयामि, अग्निं तर्पयामि, विश्वान् देवान् तर्पयामि, अग्निं तर्पयामि, इन्द्रासोमौ तृप्येताम्, इन्द्रं तर्पयामि, अग्नामरुतौ तृप्येताम्, पवमानसोमं तर्पयामि, पवमानसोमं तर्पयामि, सोमं तर्पयामि, अग्निं तर्पयामि, संज्ञानं तर्पयामि, प्रजापतिस्तृप्यतु, ब्रह्मा तृप्यतु, वेदास्तृप्यतु, देवास्तृप्यतु, ऋषयस्तृप्यतु, सर्वाणि छन्दांसि तृप्यतु, ओङ्कारस्तृप्यतु, वषःकारस्तृप्यतु, व्याहृदयस्तृप्यन्तु, सावित्रीस्तृप्यतु, यज्ञास्तृप्यन्तु, द्यावा पृथिवी तृप्येताम्, अन्तरिक्षं तृप्यतु, अहोरात्राणि तृप्यन्तु, सांख्यास्तृप्यन्तु, समुद्रास्तृप्यन्तु, नद्यस्तृप्यन्तु, गिरयस्तृप्यन्तु, क्षेत्र औषधी, वनस्पति, गन्धर्वाः, अप्सरसः तृप्यन्तु, नागास्तृप्यन्तु, वयांसि तृप्यन्तु, गावस्तृप्यन्तु, साध्यास्तृप्यन्तु, विप्रास्तृप्यन्तु, यक्षांसि तृप्यन्तु, रक्षांसि तृप्यन्तु, भूतानि तृप्यन्तु, एवमन्दानि तृप्यन्तु.
tie your top cloth around your waist like this and wear the sacred thread like a mala. Fold your fingers and keep your thumb up and pour water inside your hand as you say Tripyantu. Shadarchanastrypyanto, Shadarchanastrypyanto, Madhyamastrypyanto, Madhyamastrypyanto, Kritsamadastripyanto, Kritsamadastripyanto, Vishwamitrastripyato, Vishwamitrastripyato, Vamadevastripyato, Vamadevastripyato, Atristripyato, Atristripyato, Bharadvajastripyato, Bharadvajastripyato, Vasishtastripyato, Vasishtastripyato, Pragadastripyanto, Pragadastripyanto, Pavamanyastripyanto, Pavamanyastripyanto, Kshudrasutrastripyanto, Kshudrasutrastripyanto, Mahasuktastripyanto, Mahasuktastripyanto. If your dad is alive, wear the sacred thread around your wrist like this and perform the rituals as seen. If your dad is not alive, wear it all the way to your left side and add some sesame seeds inside the Panchapatra vessel with water. This need not be added for those whose father is alive. Continue to perform rituals reciting the mantras. Sumantu Jaimani, Vaishampayana, Pailashutra, Bhashya Bharata, Mahabharata, Dharmacharyaha, Tripyantu, Sumantu Jaimani, Vaishampayana, Pailashutra, Bhashya Bharata, Mahabharata, Dharmacharyaha, Tripyantu, Sumantu Jaimani, Vaishampayana, Pailashutra, Bhashya Bharata, Mahabharata, Dharmacharyaha, Tripyantu, Jananti, Bahavi, Garya, Gautama, Shakalya, Babravya, Mandavya, Mandukeyaha, Tripyantu, Jananti, Bahavi, Garya, Gautama, Shakalya, Babravya, Mandavya, Mandukeyaha, Tripyantu, Jananti, Bahavi, Garya, Gautama, Shakalya, Babravya, Mandavya, Mandukeyaha, Tripyantu, Gargi, Vachagnavi, Tripyantu, Gargi, Vachagnavi, Tripyatu, Gargi, Vachagnavi, Tripyatu, Vadabha, Prathiteyi, Tripyatu, Vadava, Prathiteyi, Tripyatu, Vadava, Prathiteyi, Tripyatu, Sulabha, Maitreyi, Tripyatu, Sulabha, Maitreyi, Tripyatu, Sulabha, Maitreyi, Tripyatu, Kaholam, Tarpayami, Kaholam, Tarpayami, Kaholam, Tarpayami, Kaushidakam, Tarpayami, Kaushidakam, Tarpayami, Kaushidakam,
तर्पयामि महाकौशीदकं तर्पयामि महाकौशीदकं तर्पयामि महाकौशीदकं तर्पयामि पैण्यं तर्पयामि पैण्यं तर्पयामि पैण्यं तर्पयामि महापैण्यं तर्पयामि महापैण्यं तर्पयामि महापैण्यं तर्पयामि सुयज्ञं तर्पयामि सुयज्ञं तर्पयामि साङ्ख्यायनं तर्पयामि साङ्ख्यायनं तर्पयामि साङ्ख्यायनं तर्पयामि ऐद्रेयं तर्पयामि ऐद्रेयं तर्पयामि ऐद्रेयं तर्पयामि महेद्रेयं तर्पयामि महेद्रेयं तर्पयामि महेद्रेयं तर्पयामि शाकलं तर्पयामि शाकलं तर्पयामि शाकलं तर्पयामि बाष्कलं तर्पयामि बाष्कलं तर्पयामि बाष्कलं तर्पयामि सुजातवस्त्रं तर्पयामि सुजातवस्त्रं तर्पयामि सुजातवस्त्रं तर्पयामि औदवाहिं तर्पयामि औदवाहिं तर्पयामि औदवाहिं तर्पयामि महोदवाहिं तर्पयामि महोदवाहिं तर्पयामि महोदवाहिं तर्पयामि शौजामिं तर्पयामि शौजामिं तर्पयामि शौजामिं तर्पयामि शौनकं तर्पयामि शौनकं तर्पयामि शौनकं तर्पयामि आश्वलायनं तर्पयामि आश्वलायनं तर्पयामि आश्वलायनं तर्पयामि ये चान्ये आचार्याः ते सर्वे तृप्यन्तु तृप्यन्तु तृप्यन्तु. If your dad is alive, wear the sacred thread in your usual right side position. And remove the pavitram, the sacred grass, and hold it in your right ear like this. If your dad is not alive, that is, if you are performing Amavasya Tarpana, wear the sacred thread in the left side just like before and continue to wear the pavitram in your right hand ring finger as shown. पितॄन् स्वधानमस्तर्पयामि पितॄन् स्वधानमस्तर्पयामि पितॄन् स्वधानमस्तर्पयामि पितामहान् स्वधानमस्तर्पयामि पितामहान् स्वधानमस्तर्पयामि पितामहान् स्वधानमस्तर्पयामि प्रपितामहान् स्वधानमस्तर्पयामि प्रपितामहान् स्वधानमस्तर्पयामि प्रपितामहान् स्वधानमस्तर्पयामि मात्रे स्वधानमस्तर्पयामि मात्रे स्वधानमस्तर्पयामि मात्रे स्वधानमस्तर्पयामि पितामही स्वधानमस्तर्पयामि पितामही स्वधानमस्तर्पयामि पितामही स्वधानमस्तर्पयामि प्रपितामही स्वधानमस्तर्पयामि प्रपितामही स्वधानमस्तर्पयामि प्रपितामही स्वधानमस्तर्पयामि. If your mother is alive, recite the following mantras and actions. Do not perform this ritual if your mother is not alive. पितामहीन् स्वधानमस्तर्पयामि पितामहीन् स्वधानमस्तर्पयामि पितामहीन् स्वधानमस्तर्पयामि प्रपितामहीन् स्वधानमस्तर्पयामि प्रपितामहीन् स्वधानमस्तर्पयामि प्रपितामहीन् स्वधानमस्तर्पयामि पितुः पितामहीन् स्वधानमस्तर्पयामि पितुः पितामहीन् स्वधानमस्तर्पयामि पितुः पितामहीन् स्वधानमस्तर्पयामि. If your mother is not alive, perform and recite these mantras. मात्रे स्वधानमस्तर्पयामि मात्रे स्वधानमस्तर्पयामि मात्रे स्वधानमस्तर्पयामि
पितामही स्वधा नमस्तर्पयामि पितामही स्वधा नमस्तर्पयामि पितामही स्वधा नमस्तर्पयामि प्रपितामही स्वधा नमस्तर्पयामि प्रपितामही स्वधा नमस्तर्पयामि प्रपितामही स्वधा नमस्तर्पयामि. Shift your sacred thread to the usual right side position and keep the pavitram, the sacred grass ring, on your right ear. Empty the water in the Panchapatra only if you had added sesame seeds to it. Add fresh water to the Panchapatra and then perform Achamanam. अच्युताय नमः अनंताय नमः गोविंदाय नमः केशव नारायण माधव गोविंद विष्णु मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर. यज्ञोपवीत धारण संकल्पम आचम्य. अच्युताय नमः अनंताय नमः गोविंदाय नमः केशव नारायण माधव गोविंद विष्णु मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर. Take the pavitram from your right ear, wear it in your right hand ring finger and then worship to Lord Ganesha. शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्न उपशान्तये. Perform pranayamam. ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवस्वरो. ओम ओम ओम. Continue to perform and recite the Sankalpam mantras. ममोपार्थ समस्त द्विरितक्षय द्वारा श्री परमेश्वर प्रीत्यर्थं शौतस्मार्त विहित नित्यकर्म अनुष्ठान सदाचार योग्यता सिद्ध्यर्थं ब्रह्मतेजसः अभिवृद्ध्यर्थं यज्ञोपवीत धारणं करिष्ये. यज्ञोपवीत धारणं करिष्ये. Clean your hands with water and recite this mantra. अप उपस्पृश्य. Take the new sacred thread, the Yajnopavita, and keep it around your thighs like this. Unmarried men shall wear one sacred thread. Married men shall wear 2 or even 3 based on your roots and traditions followed or suggested by your family purohit. Please repeat the following mantras and actions. अस्य श्री यज्ञोपवीत धारण महामन्त्रस्य परब्रह्म ऋषिः तृष्टुप् छन्दः परमात्मा देवता यज्ञोपवीत धारणे विनियोगः. Take one sacred thread and keep the Brahmamudi, the knot, in the right hand facing up. Keep the left hand touching the Panchapatra. Please repeat the following mantras.
यज्ञोपवीतं परमं पवित्रं प्रजापतेः यत्सहजं पुरस्तात् आयुष्यम् अग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं फलमस्तु तेजः ॐ Wear the sacred thread and then touch your right ear. ॐ ॐ ॐ Remove the pavitram from your hand and keep it in your right ear. Then perform achamanam. अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः केशव नारायण माधव गोविन्द विष्णु मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर. Married men shall wear another sacred thread. Take the pavitram and wear it in your right hand ring finger. Take the second sacred thread and hold it as earlier, reciting the mantras again. यज्ञोपवीतं परमं पवित्रं प्रजापतेः यत्सहजं पुरस्तात् आयुष्यम् अग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं फलमस्तु तेजः ॐ. Wear the second sacred thread. Remove the pavitram from the finger and then keep it in your right ear and perform achamanam. अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः केशव नारायण माधव गोविन्द विष्णु मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर. For those who wear the third sacred thread, again wear the pavitram in your right hand ring finger. Take the third sacred thread, bring it to position and recite the Yajñopavitam mantras again. यज्ञोपवीतं परमं पवित्रं प्रजापतेः यत्सहजं पुरस्तात् आयुष्यम् अग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं फलमस्तु तेजः ॐ. Wear the third sacred thread as well. Remove the pavitram from your right finger and then shift it to your right ear. And then do achamanam. अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः केशव नारायण माधव गोविन्द विष्णु मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर. Again, wear the pavitram in your right hand ring finger. Recite the following mantras and remove the old sacred thread. उपवीतं भिन्नतन्तुं जीर्णं कस्मलतूषितं विसृजामि जले ब्रह्म वर्चः दीर्घायुः अस्तु मे. And remove the old sacred thread. Pour some water on the old sacred thread. Pray and then throw it away to your left side. Shift the pavitram from the finger to your right ear and perform achamanam. अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः
केशव नारायण माधव गोविन्द विष्णु मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर. Bear the pavitram again in your right hand ring finger. And then take 2 pieces of sacred grass. Put them under your legs and wash your hands. Apa upasprishya. Take 2 pieces of sacred grass again and fold it along with the pavitram. Darbhane dharayamanaha shuklambaradharam vishnum shashivarnam chaturbhujam prasannabadanam dhyayete sarvavigna upashamtaye. Om bhuho Om bhuvaha Om suvaha Om mahaha Om janaha Om tapaha Om satyam तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवस्वरो. ॐ ॐ ॐ ममोपार्थ समस्त दुरितक्षयद्वारा श्रीपरमेश्वर प्रीत्यर्थं श्रावण्यां पौर्णमास्याम् अध्याय उपाकर्माणि वेदारम्भनं करिष्ये. श्रावण्यां पौर्णमास्याम् अध्याय उपाकर्माणि वेदारम्भनं करिष्ये. Remove the sacred grass darba and then throw it away to your left side. Apa upasprishya. Watch the video carefully, repeat the mantras and follow the actions. गायत्र्या विश्वामित्र ऋषिः सविता देवता. गायत्री छन्दः अग्निमीले इत्यादीनां मधुच्छन्दादयः ऋषयः अग्नादयो देवताः. गायत्रीनि छन्दांसि वेदारम्भ स्वाध्याय जपे विनियोगः. Take 2 pieces of sacred grass and hold it in the right hand with the left hand below, holding the right hand as shown in the video. Recite the following mantras. ॐ भूर्भुवः सुवः तत्सवितुः वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. ॐ भूर्भुवः सुवः तत्सवितुः वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. ॐ अग्निमीले पुरोहितं यज्ञस्य देवमृत्विजं होतारं रत्नधातमम् अग्निः पूर्वेभिः ऋषिभिः ईड्याः
नूतनैः ऋत स देवान् एह वक्षति अग्निना रयिमश्नवत् पोषमेव दिवे दिवे यशसं वीरवत्तमम् अग्नेयं यज्ञमध्वरम् विश्वतः परिभूरसि स यद्देवेषु गच्छति अग्निर्होता कविक्रातुः सत्यश्चित्रश्रवस्तमः देवो देवेभिः आगमत् यतङ्ग दाशुषे त्वम् अग्ने भद्रं करिष्यसि तवेत्तत् सत्यमङ्गिरः उपत्वाग्ने दिवे दिवे दोषावस्तः धिया वयं नमो भरन्त एमासि राजन्त मध्वराणां कोपामृतस्य दीदीविं वर्धमानं स्वेदमे सनः पितेव सूनवे अग्ने सूपायनः भव स च स्वानः स्वस्तये वायवायाहि दर्शत इषेत्वा ऊर्जेत्वा उपायवस्तः देवो वः सविता प्रापयतो श्रेष्ठतमाय कर्मणे अग्न आयाहि वीतये गृणानः हव्यतातये निहोता सत्सि बर्हिषि शन्नो देवी अभिष्टाय आपो भवन्तु पीतये शंयोः अभिश्रावन्तु नः अतैतस्य समान्नायस्य समाम्नायः समाम्नातः मयरसत जभन लघुसंहितं गौः गुमा जुमा क्षुमा पंच संवत्सरमयम्
अत शिक्षां प्रवक्ष्यामि अयुवुन् ऋलङ् य औङ् ऐ औच अयवरट् लन् जपन् कठतवतश् जपकटतश् ख फ च ठ त चठतव् कवैः चषर् हल् इति माहेश्वर सूत्राणि वृद्धिरातै च योगेश्वरं याज्ञवल्क्यं नारायणं नमस्कृत्य अतातौ धर्मजिज्ञासा अतातौ ब्रह्मजिज्ञासा तच्छंयो रावृणीमहे गातुं यज्ञाय गातुं यज्ञपातये देवीः स्वस्तिरस्तु नः स्वस्तिः मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपते शं चतुष्पते हरिः ओम। Fold the sacred grass that you are holding as shown and tuck it in your hips. Pray reciting this mantra. स्वीकृता वै वेदाः। Remove the pavitram and untie the knot completely. Throw it away to the left side and perform achamanam. अच्युताय नमः, अनंताय नमः, गोविंदाय नमः, केशव, नारायण, माधव, गोविंद, विष्णु, मधुसूदन, त्रिविक्रम, वामन, श्रीधर, ऋषिकेश, पद्मनाभ, दामोदर। ओम। With this, your Upakarma ritual is completed. As a follow-up, perform Gayatri meditation tomorrow by chanting Gayatri Mantra 1008 times. If you liked our service, don't forget to contribute using the link below this video. It will be of great help to us as we are self-funded. Part of your contribution is also shared with the Gurus, without whose guidance this content is not possible.